आचार्य। श्री शंकराचार्य महात्मानं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणालसानं सुखाय गुरुवे कम्पे प्रपन्नम्। ह्यः अन्ते द्विविधम् आवरणम् इति विषयः निरूपितः आसीत्। तत्र अनुमित्यादिस्थलेषु वृत्त्या आवरणस्य अभिभवः भवति न वा इति प्रश्नं कृत्वा तदग्रे तत्र आवरणं द्विविधं भवति। असत्वापादकम् आवरणम् अभानापादकम् आवरणं। तत्र उभयोरपि आवरणयोः अभिभवः प्रत्यक्षवृत्त्या भवति, अपरोक्षा वृत्तिः यत्र भवति तत्र भवति। परन्तु परोक्षावृत्तिः यत्र भवति तत्र तु केवलम् असत्वापादकस्य आवरणस्य नाशः केवलं भवति, अभानापादकस्य आवरणस्य नाशः न भवति इति उक्तम्। अतः एव अनुमानादिस्थलेषु केवलम् अस्ति इति प्रतीतिः भवति, भाति इति प्रतीतिः न भवति इति उक्त्वा अभानापादकम् आवरणं न नश्यति इति कृत्वैव पीतशङ्खः इत्यादिषु किं साक्षात्कारि भ्रमनिवृत्तिः न भवति इति च उक्तम्। तत्र अयमेकः अंशः। पीतशङ्खः इत्यादिषु सः यः भ्रमो वर्तते सः सोपाधिकः अपरोक्षभ्रमः इत्युच्यते। सोपाधिकः नाम उपाधिसहितः दोषसहितः वर्तते। तर्हि यावत्पर्यन्तं तत्र दोषः वर्तते तावत्पर्यन्तं तत्र अभानापादकस्य आवरणस्य नाशः न भवति इति कृत्वा यद्यपि पीतशङ्खः इत्यादिषु स्थानेषु वृत्तिः तद्देशं गच्छति, परन्तु तत्र प्रतिबन्धकं वृत्त्या आवरण अभिभवार्थं किञ्चित् प्रतिबन्धकं पित्तादिदोषरूपं वर्तते इति कृत्वा सोपाधिकभ्रमस्थलेषु तत्र दोषनिवृत्तिपर्यन्तं बाधा किम् अभानापादक आवरणस्य नाशः न भवति। अतः तत्र अभानापादक आवरण अनिवृत्त्या साक्षात्कारिभ्रमाः सोपाधिकसाक्षात्कारिभ्रमाः न निवर्तन्ते इति द्रष्टव्यम्। ततऊर्ध्वं च तस्मात् निर्धर्मकस्यापि आत्मनः अविद्यान्तःकरण तादात्म्याध्यासात् तद्धर्म कर्तृत्व भोक्तृत्वाद्यध्यासः उपपद्यते इति च उक्तम्। तत्र प्राक् अध्यासः नोपपद्यते इति किञ्चित् उक्तमासीत्। तस्य उपसंहारः अत्र कृतः किमिति तस्मात् निर्धर्मकेऽपि आत्मनि एतादृशः व्यवहारः सम्भवति इति। इतः परम् अपरः प्रश्नः क्रियते, ननु इति। ननु त्वन्मते अनिर्वचनीय अभ्युपगमात् आद्ये कर्तृत्वादयः अन्तःकरणधर्माः आत्मनि अध्यस्यन्ते ते अनिर्वचनीयाः तत्र उत्पद्यन्ते इति वाच्यम्। तत्र अस्माकं वेदान्तसिद्धान्ते भ्रमस्थले अनिर्वचनीयः पदार्थः उत्पद्यते इत्यङ्गीक्रियते। आरोप्यम् अनिर्वचनीयम् उत्पद्यते इत्यङ्गीक्रियते। यथा शुक्तौ इदं रजतम् इति स्थले शुक्त्यज्ञानेन अनिर्वचनीयं रजतम् उत्पद्यते, तत् तत्र प्रतीयते इति सिद्धान्तः। अनिर्वचनीयम् तत्र विषयः लब्धः अस्ति किल, कुत्र अस्ति इति, कुत्र चलति इति। मम निकटे यत् PDF अस्ति तत्र कश्चन भेदः अस्ति। अत्र न्यायरत्नावली इति या टीका वर्तते तत्र तु पेज् नम्बर् किमिति वदामि, 116 पेज् नम्बर् वर्तते ग्रन्थे, PDF मध्ये न, ग्रन्थे। सम्यक्, अस्तु अग्रे गच्छामः। तर्हि वेदान्तसिद्धान्ते किमिति उक्तमासीत् इदानीं, यत्र भ्रमो भवति तत्र अनिर्वचनीयः पदार्थः उत्पद्यते इति सिद्धान्तः उच्यते। तर्हि किं तावता किं प्रकृते कः आक्षेपः तदादाय क्रियते इति चेत्, आत्मनि अन्तःकरणधर्माः ये वर्तन्ते कर्तृत्वं भोक्तृत्वम् इत्यादयः ते अध्यस्यन्ते इति उक्तम्। आत्मनि यथार्थतया कर्तृत्वं भोक्तृत्वं नास्ति,
परन्तु तत्र अन्तःकरणनिष्ठं कर्तृत्वं भोक्तृत्वम् इत्यादिकं यद्वर्तते तद् आरोप्यते इति उक्तम्। तर्हि हा सम्यक् स्क्रीन् शेरिङ्ग् अपेक्षते वा? अस्तु अग्रे वदामि। तर्हि आत्मनि अंतःकरणनिष्ठ कर्तृत्व भोक्तृत्वादयः आरोप्यन्ते इति उक्तम्। तर्हि आत्मनि तेषाम् अनिर्वचनीयानाम् उत्पत्तिः वक्तव्या। तर्हि आत्मनि यदि कर्तृत्वं भोक्तृत्वं सर्वम् उत्पद्यते इत्युच्यते तर्हि आत्मनि प्रातीतिकाः प्रातिभासिकाः अनिर्वचनीयाः कर्तृत्व भोक्तृत्वादयः वर्तन्ते। अंतःकरणे च व्यावहारिकाः कर्तृत्व भोक्तृत्वादयः वर्तन्ते इति कृत्वा पृथक् रूपेण तद्गततया आत्मगततया कर्तृत्वादीनाम् अनुभूतिः अंतःकरणगततया तत्र व्यावहारिकतया वर्तमानानां किं तत्र आत्मनि प्रातीतिकं कर्तृत्वादिकम् अस्ति, अंतःकरणे व्यावहारिकं कर्तृत्वादिकम् अस्ति इति कृत्वा तद् अंतःकरणनिष्ठं व्यावहारिकं कर्तृत्वादिकं च कुतो न भाति इति प्रश्नः। प्रश्नः अवगम्यते इति भाति। आत्मनि वर्तमानं प्रातीतिकं कर्तृत्वादिकम् अंतःकरणे वर्तमानं व्यावहारिकं कर्तृत्वादिकम् उभयमपि पृथक्तया कुतो न भाति इति प्रश्नः। तत्र एकम् उदाहरणमपि दीयते। जपाकुसुमस्थले जपाकुसुमस्य पुरतः यदा स्फटिकं स्थापयामः तदा स्फटिके रक्तभ्रमो भवति, रक्तिमा भ्रमो भवति। सर्वेषां निकटे पीडीएफ अस्ति इति भाति। स्क्रीन् शेरिङ्ग् अपेक्षा यदि नास्ति तर्हि मास्तु। अस्तु अग्रे। जपाकुसुमस्थले स्फटिकं यदा स्थापयामः तदा स्फटिके रक्तिमा भ्रमो भवति। अत्र स्फटिके यथा रक्तिमा प्रतीयते तद्वत् जपाकुसुमे अपि रक्तिमा प्रतीयते। जपाकुसुमे रक्तिमा प्रतीयते, स्फटिके अपि रक्तिमा प्रतीयते यथा तद्वत् आत्मनि अपि कर्तृत्वादीनां प्रतीतिः अंतःकरणे अपि कर्तृत्वादीनां प्रतीतिः इति पृथक्तया भानं कुतो न भवति इति प्रश्नः। तत्र उच्यते पृथक्तया भानं तु न भवति इति सिद्धमेव। तत्र हेतुरुच्यते कुतो न भवति इति। जपाकुसुमस्थले तावत् जपाकुसुमम् एकं धर्मी, स्फटिकम् एकं धर्मी, तयोः उभयोः पृथक्तया भानं वर्तते। जपाकुसुमे तत्र जपाकुसुमस्थले यदा स्फटिके रक्तिमा भ्रमो भवति तदा स्फटिकस्य धर्मिणः जपाकुसुमस्य धर्मिणश्च पृथक्तया भेदग्रहो वर्तते, विवेकेन ग्रहो वर्तते इति कृत्वा उभयत्रापि रक्तिमा ज्ञानं भवितुमर्हति। उभयत्र वर्तमाना रक्तिमा तत्र प्रतीयते च। परन्तु प्रकृते तावत् तयोः आत्मान्तःकरणयोः तादात्म्याध्यासात् आत्मनि तादात्म्येन अंतःकरण मध्यस्थमस्ति इति कृत्वा अंतःकरणस्य आत्मनश्च भेदेन विवेकेन ग्रहो नास्ति, विवेकेन तेषां तयोः ज्ञानं नास्ति इति कृत्वा आत्मनि अंतःकरणगतं कर्तृत्वादिकम् आरोपितमेव केवलं प्रतीयते, न पृथक्तया तयोः भानं भवति इति समाधानम् एकम् उच्यते। अत्र इदं समाधानं आत्मनि अपि कर्तृत्वादिकं वर्तते, अंतःकरणे अपि कर्तृत्वादिकं पृथक् वर्तते इति पक्षमादाय अत्र आत्मनि कर्तृत्वं भोक्तृत्वं सर्वम् उत्पद्यते इति कृत्वा तत्रापि किञ्चित् कर्तृत्वं भोक्तृत्वं वर्तते, अंतःकरणे तु व्यावहारिकं कर्तृत्वं भोक्तृत्वं वर्तते इति पक्षमादाय समाधानं किमुच्यते। अंतःकरणस्य आत्मनश्च धर्मिणोः उभयोः भेदेन ग्रहः विवेकेन ग्रहो नास्ति यथा जपाकुसुमस्थले वर्तते। अतः अत्र तयोः पृथक्तया भानं नास्ति, विवेकेन भानं नास्ति इति कृत्वा तत्र किं कर्तृत्वादीनाम् उभयथा भानं न भवति इति समाधानम् उच्यते। इदानीम् अपरं समाधानम् उच्यते। तत्र
पृथक्तया किं कर्तृत्वादीनाम् उत्पत्तिः न भवति इति पक्षमादाय तत्र किमुच्यते इति चेत् अन्तःकरणमेव कर्तृत्वादि विशिष्टं सत् तत्र तादात्म्येन आरोप्यते इति। अतः यतः कर्तृत्वादि विशिष्टस्य अन्तःकरणस्य एव आत्मनि तादात्म्येन अध्यासो भवति, अतः अन्तःकरणनिष्ठाः एव ते आत्मगततया प्रतीयन्ते, अतः न तत्र उभयथा कर्तृत्वादिकं वर्तते, अतः तत्र उभयथा भानं न भवति। यतः पृथक् रूपेण कर्तृत्वं भोक्तृत्वम् उभयत्र न वर्तते, अतः तत्र भानं न भवति इति। उभयत्र पृथक् रूपेण कुतो न वर्तते? यतः एतादृश कर्तृत्व भोक्तृत्वादि धर्म विशिष्टस्य एव अन्तःकरणस्य आत्मनि अध्यासः भवति इति कृत्वा। इदानीं पङ्क्तिं पठामि, पश्यन्तु। ननु त्वन्मते अनिर्वचनीय ख्याति अभ्युपगमात् आद्ये कर्तृत्वादयः अन्तःकरण धर्माः आत्मनि अध्यस्यन्ते, ते अनिर्वचनीयाः तत्र उत्पद्यन्ते इति वाच्यम्। तथा च व्यावहारिक प्रातीतिक भेदेन कर्तृत्व भोक्तृत्वादीनां द्विधा अवभासः स्यात् इति आक्षेपः। न स्यात् इति अग्रे समाधानमुच्यते। तादात्म्याभिमानेन अविवेकात्, तादात्म्येन अन्तःकरणस्य आत्मनि अध्यासो भवति इति कृत्वा तयोः अविवेको वर्तते, तयोर्मध्ये भेदेन ग्रहो न वर्तते इति कृत्वा तत्र पृथक्तया भानं न भवति इति एकं समाधानम्। अपरं समाधानम् अग्रे उच्यते। सकल धर्म विशिष्टस्यैव अन्तःकरणस्य आत्मनि अध्यस्तत्वेन द्वयाभावात्वा, सकल धर्म विशिष्टस्यैव अन्तःकरणस्य आत्मनि अध्यासः भवति इति कृत्वा उभयं तत्र नैव वर्तते, अतः तत्र द्विधा अवभासः न भवति इति समाधानम्। अपरमपि समाधानं तत्र किम् अनिर्वचनीयं कर्तृत्वं भोक्तृत्वं सर्वम् उत्पद्यते इति यदुक्तं, तत्रापि समाधानं किं नाम अनिर्वचनीयं तत्र न उत्पद्यते इत्येव। अस्माभिः तत्र परिभाषायां यत्र आरोप्यं सन्निकृष्टं तत्र अनिर्वचनीयम् आरोप्यम् उत्पद्यते इति नाङ्गीक्रियते, अन्यथा ख्यातिरेव अङ्गीक्रियते इति तत्र यथा उक्तं तद्वदेव अत्रापि अन्तःकरणं सन्निकृष्टम् इति कृत्वा तत्र वर्तमानमेव कर्तृत्वं भोक्तृत्वम् अत्र आरोप्यते इति वक्तुं शक्यम्। अतः अनिर्वचनीयं तत्र पृथक् उत्पद्यते इति वक्तव्यमपि नास्ति इति अयमपि विषयः समाप्तः। अग्रे तस्मात् इति प्रथमस्य श्लोकस्य अर्थः इदानीम् उपसंह्रियते। तस्मात् एकस्य आत्मनः उपाधिभेदेन प्रमात्रादि व्यवस्थोपपत्तेः न सौगतमतापत्तिः न वा विरोधः इति। तत्र बहु प्राक् पूर्वपक्षिणा एवं प्रश्नः कृतः आसीत्। एकस्यैव आत्मनः प्रमाण प्रमेय प्रमिति प्रमात्ररूपता च विरुद्धा। एकस्यैव आत्मनः प्रमाण प्रमेय प्रमिति प्रमात्ररूपता च विरुद्धा। अविरोधाभ्युपगमेव सौगतमतापत्तिः इति प्राक् आक्षेपः कृतः। तत्र सर्वत्रापि उपाधिकृतः व्यवहारः सम्भवति आत्मनि इति एतावता प्रबन्धेन तस्य समाधानं कृत्वा निगमनं क्रियते। तस्मात् एकस्य आत्मनः उपाधिभेदेन प्रमात्रादिव्यवस्थोपपत्तेः न सौगतमतापत्तिः न वा विरोधः इति। एवमेव अग्रेपि ये ये आक्षेपाः क्रियन्ते तेषां समाधानम् अग्रे उपपादयिष्यते इति अग्रे उच्यते। अन्याः अपि व्यवस्थाः स्पष्टतरम् उपरिष्टाद् उपपादयिष्यन्ते। उपरिष्टात् नाम अग्रे उपपादयिष्यन्ते इत्यर्थः। तस्मात् इति पुनः अन्यन्निगमनं क्रियते। तस्मात् ज्ञानरूपस्य आत्मनः सुषुप्तौ अव्यभिचारित्वात् देहेन्द्रियादीनां च व्यभिचारित्वात् दृश्यत्वाच्च तत्र तत्र आत्मबुद्धिः तेषां तेषां वादिनां भ्रान्तिरेव इति औपनिषदमेव मतं प्रमाणम् इति सिद्धम्। तत्र देहेन्द्रियादिषु आत्मबुद्धिः अन्यैः दार्शनिकैः कृता इति पूर्वम् अस्माभिः श्रुतं स्यात्। तर्हि देहेन्द्रियादयः यत्र वर्तन्ते तत्र
आत्मबुद्धिः देहेन्द्रियादयः यत्र न वर्तन्ते तत्र आत्मबुद्धिः यदि न स्यात् तर्हि तथा स्यात्। परन्तु यत्र देहेन्द्रियादयः वर्तन्ते तत्र आत्मबुद्धिः इति किं जागृतावस्थायां सम्भवति सम्यक्। परन्तु यत्र देहेन्द्रियादयः न वर्तन्ते सुषुप्तौ तत्र आत्मबुद्धिस्तु आत्मा तु वर्तते, ज्ञानरूपः आत्मा तत्र वर्तते इति कृत्वा देहेन्द्रियादीनाम् अभावेपि आत्मा वर्तते इति दृश्यते इति कृत्वा तत्र व्यभिचारो दृष्टः। अतः तत्र तत्र देहेन्द्रियादिषु यः आत्माभिमानः अयमात्मा इति यः अभिमानः स सर्वोऽपि भ्रान्तिरूपः इति समाधानम्। अपि च देहेन्द्रियादीनां तावत् दृश्यत्वं वर्तते, आत्मनः तावत् अदृश्यत्वं वर्तते इति कृत्वा दृश्यत्व अदृश्यत्वाभ्यां तत्र तत्र पुनः आत्मबुद्धिः भ्रान्तिः इति हेतुद्वयेन अत्र तस्य भ्रान्तित्वं साध्यते। तेषां या आत्मबुद्धिः अस्ति तस्याः भ्रान्तित्वं साध्यते। पश्यन्तु पुनः पंक्तिं पठामि। तस्मात् ज्ञानरूपस्य आत्मनः सुषुप्तौ अव्यभिचारित्वात् देहेन्द्रियादीनां च व्यभिचारित्वात् दृश्यत्वात् च तत्र तत्र आत्मबुद्धिः देहेन्द्रियादिषु आत्मबुद्धिः तेषां तेषां वादिनां भ्रान्तिरेव इति औपनिषदमेव मतं प्रमाणम् इति सिद्धम् इति प्रथमः श्लोकः परिसमाप्तः अस्ति। इतः परं द्वितीयः श्लोकः आरभ्यते। तत्र अवतरणिकारूपेण किञ्चित् उक्त्वा श्लोकः आरभ्यते। स्यादेतत् इति आदौ लिख्यते। स्यादेतन्नाम एतावता उक्तः यः प्रबन्धः सः अस्तु, मया इतः परम् अपरः आक्षेपः क्रियते इति। स्यादेतत् आत्मनः निर्धर्मकत्वम् इति भवता उच्यते। आत्मनि प्रमात्रादिव्यवहारः अध्यासकृतः भवति इति भवता उच्यते। यदि एवम् अङ्गीक्रियते तर्हि ब्राह्मणो यजेत इत्यादीनि वाक्यानि अप्रमाणानि स्युः इति एकः आक्षेपः क्रियते। कथम् इति चेत् आत्मा निर्धर्मकः इति कृत्वा आत्मनि ज्ञातृत्वं न सम्भवति। आत्मनि ज्ञातृत्वं न सम्भवति इति कृत्वा आत्मनि कर्तृत्वं न सम्भवति। यतः य एव ज्ञाता य एव जानाति स एव करोति इति लोके दृष्टम्। यदि आत्मनि ज्ञातृत्वं न सम्भवति तर्हि कर्तृत्वं न सम्भवति। यदि आत्मनि कर्तृत्वं न सम्भवति तर्हि भोक्तृत्वमपि न सम्भवति इति कृत्वा आत्मनि निर्धर्मके कर्तृत्वं भोक्तृत्वं ज्ञातृत्वं किमपि नोपलभ्यते न सम्भवति इति कृत्वा ब्राह्मणो यजेत इत्यादीनि वाक्यानि तावत् कञ्चित् ब्राह्मणम् उद्दिश्य ब्राह्मणाभिमानवन्तम् उद्दिश्य यत्किञ्चित् फलाभिसन्धिवते यः फलाभिसन्धिमान् वर्तते तं प्रति कर्मणां विधानं कुर्वन्ति, कर्माणि विदधते इति दृष्टम्। यदि आत्मनः ज्ञातृत्वं नास्ति, ब्राह्मणत्वादि अभिमानो नास्ति, भोक्तृत्वं नास्ति इति कृत्वा फलाभिसन्धिरपि नास्ति, तर्हि तत्र ब्राह्मणो यजेत इत्यादि वाक्यानि निर्विषयाणि भवन्ति इति कृत्वा अप्रमाणानि भवन्ति इति एकः प्रश्नः। अपि च तत्र यदि आत्मनः प्रमात्रादि अध्यासवशात् अध्यासमूलकत्वेन एते व्यवहाराः अथवा एतेषां प्रामाण्यमस्तु इति यदि वदति तर्हि तत्र उच्यते तथा सत्यपि पुनः तेषां वैदिकवाक्यानां वेदस्य अप्रामाण्यमेव स्यादिति। यथा लोके कश्चित् पुरतः रजतं पश्यति, शुक्तिकायां कश्चित् रजतभ्रमं प्राप्नोति, तत्रैव भ्रमिते तदादाय आभरणं करोमि इत्यपरः भ्रमितो भवति। तर्हि एतौ उभौ अपि यथा भ्रमितौ इति उच्यते तद्वत् जीवस्य आत्मनः स्वरूपज्ञानाभावात् सः किं तत्र कर्तृत्वादिकम् आरोप्य ब्राह्मणत्वादि व्यवहारं करोति, पुनः तद् ब्राह्मणत्वादिकम् आदाय श्रुतिः तत्र कर्माणि विदधते इति श्रुतिरपि भ्रमिता एव, श्रुतिरपि अप्रमाणमेव इति पुनरपि श्रुतेः अप्रामाण्यं भवति इति प्रश्नः। पंक्तिं पठामि। आत्मनः निर्धर्मकत्वे
प्रमात्रादिव्यवहारस्य अध्यासमूलकत्वे च ब्राह्मणो यजेत इत्येवमादीनि इत्येवमादीनां शास्त्राणाम् अप्रामाण्य प्रसंगः आत्मनः निर्धर्मकत्वे प्रमात्रादिव्यवहारस्य अध्यासमूलत्वे च ब्राह्मणो यजेत इत्येवमादीनां शास्त्राणाम् अप्रामाण्य प्रसंगः कुतः तत्र अग्रे हेतुरपि लिख्यते अकर्तुः अभोक्तुश्च आत्मनः प्रवृत्त्यनुपपत्तेः यदि यतः तादृशस्य निर्धर्मकस्य आत्मनः कर्तृत्वं भोक्तृत्वं सर्वं नोपलभ्यते अतः तस्य प्रवृत्तिः किम् उपपादयितुं न शक्यते अतः ब्राह्मणो यजेत इत्यादीनि वाक्यानि अप्रमाणानि भवन्ति इति अस्तु वेदस्य अप्रामाण्यम् इत्यपि वक्तुं न शक्यते यतः यदि वेदः अप्रामाणिकः स्यात् वेदस्य अप्रामाण्यं यदि स्यात् तर्हि ब्रह्मसिद्धिः न स्यात् इति अपरः आक्षेपः क्रियते इति वेदाप्रामाण्ये वेदः यदि अप्रामाणिकः भवति तर्हि ब्रह्म असिद्धिः स्यात् ब्रह्म न सिद्ध्येत् इति तो वेदस्य अप्रामाण्यं चेत् कुतः ब्रह्मसिद्धिः न भवति इति यदि पृच्छामः तर्हि तत्र उच्यते यद् ब्रह्म वर्तते तत् वेदैकगम्यं शास्त्रैकगम्यम् इति वेदान्तसिद्धान्तः वर्तते तद् ब्रह्म न प्रमाणान्तरगम्यम् अपि तु श्रुत्यैकगम्यम् इति यतः श्रुत्यैकगम्यं ब्रह्म श्रुतिश्च अप्रामाणिका श्रुतौ अप्रामाण्यं वर्तते अतः तया श्रुत्या सिद्धः अयमपि अप्रामाणिकः एव स्यात् अतः एतत् सिद्धिः ब्रह्मसिद्धिः तत्र न स्यात् इति उच्यते तर्हि ब्रह्मणः श्रुत्यैकगम्यत्वे किं प्रमाणम् इति चेत् तत्र सूत्रम् एकं लिखितं किमिति शास्त्रयोनित्वात् इति शास्त्रं योनिः यस्मिन् शास्त्रं नाम वेदः योनिः नाम प्रमाणं तर्हि शास्त्रं वेदः योनिः प्रमाणं यस्मिन् तत् ब्रह्म शास्त्रयोनि इति कृत्वा शास्त्रेण एव अधिगम्यं वर्तते इति तत्र सूत्रे उक्तमस्ति इति सूत्रेण अयं न्यायः सिद्धो वर्तते इति कृत्वा वेदस्य अप्रामाण्यं यदि भवति तर्हि ब्रह्मसिद्धिः न स्यात् अतः ब्रह्मसिद्ध्यर्थं वेद प्रामाण्य रक्षणं कर्तव्यं वेद प्रामाण्य रक्षणाय आत्मनि यः प्रमातृत्वादि व्यवहारः सः तात्विकः सः सत्यः इति अभ्युपगन्तव्यम् इति सिद्धे इति एतावत्पर्यन्तं पूर्वपक्षः क्रियते पंक्तिं पठामि पश्यन्तु वेद अप्रामाण्ये च कुतो ब्रह्मसिद्धिरपि तस्य ब्रह्मणः तन्मात्रगम्यत्वात् वेदमात्रगम्यत्वात् श्रुतिमात्रगम्यत्वात् इति तत्र किं प्रमाणं शास्त्रयोनित्वात् इति न्यायात् शास्त्रयोनित्वात् इत्यत्र अयं न्यायः कृतः किमिति ब्रह्म वेदैकगम्यम् इति तथा च अतः ब्रह्मसिद्ध्यर्थं वेदस्य प्रामाण्यं संरक्षणीयं वेदस्य प्रामाण्य संरक्षणाय प्रमातृत्वादिव्यवहारस्य सत्यत्वम् अभ्युपेतव्यम् इति प्रश्नः तथा च वेदप्रामाण्याय प्रमात्रादिव्यवहारस्य सत्यत्वम् अभ्युपेयम् इत्याशङ्क्य इत्येतावत्पर्यन्तम् आशङ्काभागः इतः परं तत्र विकल्प्य प्रश्नः क्रियते सिद्धान्तिना कथं वेदस्य अप्रामाण्यं भवता यदाक्षिप्यते तत् किं तत्त्वज्ञानात् पूर्वम् आक्षिप्यते उत तत्त्वज्ञानोत्तरम् वेदस्य अप्रामाण्यं भवता इदानीम् आक्षिप्तं तत् वेद अप्रामाण्यं वेदस्य अप्रामाण्यं किं ब्रह्मज्ञानात् प्राक् तत्त्वज्ञानात् प्राक् आक्षिप्यते वा तत्त्वज्ञानोत्तरम् आक्षिप्यते वा इति विकल्प्य प्रश्नः क्रियते यदि तत्त्वज्ञानात् पूर्वम् एतेषां वेदानाम् अप्रामाण्यम् इति शङ्का तत्तु न सम्भवति यथा स्वाप्निकपदार्थाः यावत्पर्यन्तं तद्बाधकं नोपलभ्यते तावत्पर्यन्तं प्रमाणीभूताः एव भवन्ति तद्वत् यावत्पर्यन्तं प्रपञ्चस्य बाधकं नोपलभ्यते तावत्पर्यन्तं
तत्र प्रपञ्चः सर्वोऽपि अविद्याकार्यम् इति कृत्वा अविद्यायाः नाशः यावत्पर्यन्तं नास्ति तर्हि अविद्यायाः नाशकः यावत्पर्यन्तम् अविद्यायाः नाशकं तावत् ब्रह्मज्ञानं तर्हि यावत्पर्यन्तं ब्रह्मज्ञानं न भवति तावत्पर्यन्तं तस्य बाधो नास्ति अतः तत्र प्रामाण्यं तथैव संरक्षितं भवति इति तत्र समाधानम् उच्यते पश्यन्तु तत्राद्ये अस्तु प्रश्नं पठामि प्रमात्रादिव्यवहारस्य सत्यत्वम् अभ्युपेयम् इत्याशङ्क्य किं तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् आपद्यते ऊर्ध्वं वा तत्राद्ये यदि तत्त्वज्ञानात् पूर्वं वेदस्य अप्रामाण्यम् आपद्यते इत्युच्यते तर्हि तत्र आद्ये सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन सर्वोऽपि किम् अविद्यावति किम् अविद्या यस्मिन् काले वर्तते तस्मिन्नेव काले तत्र प्रमात्रादिव्यवहारस्य सत्यत्वं यावत्पर्यन्तं तत्र बाधकं न भवति तावत्पर्यन्तं तस्य बाधः नास्ति इति कृत्वा तद्दशायाम् अविद्यादशायां तत्र बाधाभावात् निष्प्रत्यूहं निस्संशयं तत्र तस्य प्रामाण्यम् अवश्यं संरक्षितं भवति यथा स्वप्नस्य स्वाप्निकपदार्थानां यावत्पर्यन्तं तद् बाधकं नोपलभ्यते तावत्पर्यन्तं तत्काले प्रमाणत्वेन एव तत्र व्यवहारो भवति तद्वत् प्रकृते अपि व्यवहारः सम्भवति इत्याशयेन लिख्यते तत्र आद्ये सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन तद्दशायां बाधाभावात् निष्प्रत्यूहं प्रामाण्यम् इतः परं श्लोकारम्भे निदानं किमिति उच्यते द्वितीये तु इष्टापत्तिः द्वितीये नाम तत्त्वज्ञानात् परं वेदस्य अप्रामाण्यं भवति इति यदि उच्यते तर्हि तत्तु इष्टमेव तत्त्वज्ञानोत्तरं तु सर्वस्यापि अप्रामाण्यं सर्वस्यापि बाधः भवति इति कृत्वा अवश्यं तेषाम् अप्रामाण्यं मया इष्यते इति अनेन श्लोकेन उच्यते पश्यन्तु द्वितीये तु इष्टापत्तिः इत्येव आह इदमेव श्लोकेन कथ्यते इति पश्यन्तु श्लोकं पठामि न वर्णा न वर्णाश्रमाचारधर्माः न मे धारणाध्यानयोगादयोऽपि अनात्माश्रयाहं ममाध्यासः न तदेको वशिष्ठश्चिवः केवलोऽहम् इति तत्र आत्मनः न वर्णाः न वर्णाश्रमाचारधर्माः न वर्णाः न आश्रमाः न वर्ण आचाराः वर्णकृताः आचाराः न आश्रमकृताः आचाराः न वर्णधर्माः न आश्रमधर्माः न केवलम् इमे अपि तु आत्मनः धारणं ध्यानं योगः इत्यनेन अत्र समाधिः उच्यते इमे केऽपि न सन्ति आदिशब्देन च अत्र श्रवणमनन निध्यासनानां परिग्रहः क्रियते तथा च आत्मनः एतेषां सर्वेषामपि अभावः उच्यते कुतः इति चेत् तत्र हेतुत्वेन इदं लिखितम् अनात्माश्रयाहं ममाध्यासहानात् इति अनात्माश्रयाहं ममाध्यासहानात् नाम सर्वोऽपि अयं व्यवहारः यः वर्तते स सर्वोऽपि अनात्मकृत अहं मम अध्यासमूलकः एव इति कृत्वा यदा तदनात्मा नश्यति तदा तत्कृतः अध्यासो नश्यति तत्कृतः अध्यासः नश्यति इति कृत्वा तत्कृतः सर्वोऽपि व्यवहारः अप्रामाणिकः नश्यति तर्हि अन्ते अवशिष्टः शिवः केवलः अहम् इति श्लोकस्य सामान्यः अर्थः इदानीं तत्र पङ्क्तिं पठित्वा अर्थं पश्यामः न वर्णाः इति वर्णाः ब्राह्मणत्वादयः ब्राह्मणक्षत्रिय आदयः तत्र वर्णशब्देन परिगृह्यन्ते ब्राह्मणः क्षत्रियः वैश्यः शूद्रः इति आश्रमाः इत्यनेन ब्रह्मचर्यं गार्हस्थ्यं वानप्रस्थ्यं सन्न्यासः इति चत्वारः गृह्यन्ते तत्र पुनः तेषां वर्णानां ये आचाराः स्नानशौचादयः इत्थमित्थं कर्तव्यम् इत्यादि आचाराः धर्माः इत्यनेन ब्रह्मचर्य गुरुसेवादयः अत्र आचाराः धर्माः इति पृथक्तया गृहीताः यद्यपि धर्मेण एव सर्वेपि गृहीतुं शक्यन्ते स्म परन्तु आचार्यैः पृथक् गृहीतम्
तत्र आचाराः इत्यनेन शिष्टानां ज्येष्ठानाम् आचारं व्यवहारं दृष्ट्वा यत् कुर्वन्ति तद् परिग्राह्यं। धर्माः इत्यनेन श्रुतिस्मृतिविहितं यत् कर्म वर्तते तद् ग्राह्यम् इति केवलं भेदः ज्ञातव्यः। अत्र इदानीं एकः प्रश्नः स्यात्, किमिति? न वर्णाः न वर्णाश्रमाचारधर्माः इत्युक्तम्। अत्र न वर्णाश्रमाचारधर्माः इत्यनेन वर्णानाम् आचाराः धर्माश्च आश्रमाणाम् आचाराः धर्माश्च इति उभयमपि विवक्षितमस्ति। अयमर्थः कथं लभ्यते इति चेत् तदर्थं लिखन्ति द्वन्द्वद्वयगर्भ गर्भित गर्भ षष्ठी तत्पुरुषेण अयमर्थः लभ्यते। कथं तत्र विग्रहः कर्तव्यः तर्हि इति चेत् वर्णश्च वर्णाश्च आश्रमाश्च वर्णाश्रमाः आचाराश्च धर्माश्च आचारधर्माः इति द्वन्द्वद्वयं कृत्वा द्वन्द्वद्वयं कृतं। प्रथमः द्वन्द्वसमासः कः? वर्णाश्च आश्रमाश्च इति। द्वितीयः आचाराश्च धर्माश्च इति। तर्हि वर्णाश्च आश्रमाश्च वर्णाश्रमाः आचाराश्च धर्माश्च आचारधर्माः। तर्हि वर्णाश्रमाणाम् आचारधर्माः इति तत् षष्ठी तत्पुरुषसमासं कृत्वा वर्णाश्रम आचारधर्माः इति पदं सिद्धम्। तर्हि एतेन वर्णानाम् आचाराः धर्माः आश्रमाणाम् आचाराः धर्माः इति अर्थः सिद्ध्यति। पश्यन्तु, पंक्तिं पठामि। अत्र द्वन्द्वद्वय गर्भषष्ठी तत्पुरुषेण वर्णानाम् आचारधर्माः आश्रमाणाम् आचारधर्माश्च लभ्यन्ते। लभ्यन्ते नाम तत्र निषेध्यत्वेन लभ्यन्ते इति। लभ्यन्ते नाम कर्तव्यत्वेन लभ्यन्ते इति नाशयः। निषेध्यत्वेन न मे सन्ति इमे सर्वेपि न सन्ति इति निषेध्यत्वेन लभ्यन्ते इत्याशयः। इतः परम् अग्रे धारणा बाह्यविषयत्यागेन आत्मनि मनसः स्थैर्यम्। अत्र बाह्यविषयत्यागेन मनसः स्थैर्यम् इति लिखितम्। आत्मनि मनसः स्थैर्यम् इति आशयः ग्राह्यः। ध्यानं नाम परमात्मचिन्तनं। तत्र मनसः स्थैर्यम् इत्यत्र धारणा विच्छिद्य विच्छिद्य भवति, ध्यानं तु एकदा एव क्रमेण भवति इति कृत्वा अयं भेदः धारणा ध्यानयोः। धारणा नाम बाह्यविषयत्यागेन मनसः स्थैर्यं विच्छिद्य विच्छिद्य भवितुमर्हति। ध्यानं नाम निरन्तरं परमात्मचिन्तनं। योगः नाम चित्तवृत्तिनिरोधः। अत्र समाधिः विवक्षितः वर्तते। योगः चित्तवृत्तिनिरोधः। आदिशब्देन श्रवणमननादयः गृह्यन्ते। तत्र साधनत्वेन ये ये विधीयन्ते सर्वेषामपि अत्र आदिशब्देन परिग्रहः भवति। एते सर्वे न मे सन्ति आत्मनः न सन्ति इति उक्तम्। कुतः? तत्र हेतुः कः इति चेत् तेषां सर्वेषां ज्ञानोत्तरकालम् असत्त्वे ज्ञानोत्तरं तेषाम् असत्त्वे हेतुः उच्यते अनात्माश्रयाहं ममाध्यासहाना इति। तत्र अनात्मा इत्यनेन न आत्मा अनात्मा इति तत्र विग्रहः। अत्र नयः अभावः न अर्थः अपितु विरोधिनी इत्यर्थः। विरोधः तत्र अर्थः। विरोधे अर्थे तत्र नयः प्रयोगः कृतः वर्तते। तर्हि अनात्मा इत्यस्य आत्मविरोधी इत्यर्थः। प्रकृते आत्मविरोधी इत्यनेन अविद्या गृह्यते। तत्रापि पुनः आत्मविरोधी इत्यनेन आत्मज्ञानविरोधी इत्येव अर्थः ग्राह्यः। तर्हि अनात्मा आत्मविरोधिनी अविद्या। तदाश्रयः तदाश्रयः नाम तत्प्रयुक्तः तदुपादानः। तत् अविद्या उपादानं यस्य तदुपादानः सर्वोऽपि अध्यासः इति। तर्हि तदुपादानः तदाश्रयः अविद्याश्रयः यः अहं ममकाराद्यध्यासः तस्य समूलस्यापि तत्त्वज्ञानेन हाना। सर्वस्यापि तत्त्वज्ञानेन हानं भवति, नाशः भवति इति कृत्वा तत्प्रयुक्तवर्णाश्रमादिव्यवहारः आत्मनः नास्ति इत्यर्थः। तर्हि आत्मनः वर्णाः वर्णाश्रमाचारधर्माः धारणाध्यानयोगादयः केऽपि न सन्ति। कुतः इति चेत् सर्वेषामपि
अविद्या प्रयुक्त अध्यास मूलत्वं वर्तते। यदा तत्त्वज्ञानेन अविद्या नश्यति तदा तत्प्रयुक्ताः अध्यासाः नश्यन्ति। यतः अध्यासाः नश्यन्ति ततः तत्प्रयुक्ताः सर्वेपि वर्णाश्रमादयः नश्यन्ति इति कृत्वा तत्काले तेषाम् अभावात् एकः एव अवशिष्टः शिवः केवलः अहम् इति श्लोकार्थः। इतः परं द्वितीयः श्लोकः तृतीयः श्लोकः। तृतीये श्लोके पुनरपि वर्णाश्रमादिव्यवहारस्य मिथ्यात्वं साधयितुं प्रयासः क्रियते। यद्यपि एतेषां सर्वेषामपि वर्णाश्रमादिव्यवहाराणां मिथ्याज्ञानमूलत्वेन मिथ्यात्वं सिद्धम्। ये मिथ्याज्ञानमूलाः ते अपि मिथ्याभूताः एव भवन्ति। अत्र मिथ्याज्ञानम् इत्यनेन मिथ्या च तदज्ञानं च इति अर्थः न ग्राह्यः। सूत्रभाष्ये सर्वत्र मिथ्या च तदज्ञानं च इति विग्रहः कृतः। प्रकृते तु मिथ्याभूतं यत् ज्ञानं तत्र अध्यासः अहं ममादि अध्यासः विवक्षितः अस्ति, देहाभिमानः विवक्षितः अस्ति। तर्हि सर्वोऽपि अयं सर्वोऽपि अयं यः व्यवहारः वर्तते सः मिथ्याज्ञानमात्रमूलः इति कृत्वा मिथ्याज्ञानमूलत्वादेव तस्य मिथ्यात्वं वर्तते। तमेव अर्थं पुनः दृढयितुम् अग्रे श्लोकः लिख्यते। कथं तस्य दार्ढ्यं क्रियते इति चेत् अनेन क्रमेण मिथ्याज्ञान सत्वे वर्णाश्रमादि व्यवहारसत्वं, मिथ्याज्ञानाभावे वर्णाश्रमादि व्यवहाराभावः इति अन्वय व्यतिरेकाभ्यां तत्र अनयोः कार्यकारणभावः गृह्यते। सर्वत्रापि यत्र यत्र कार्यकारणभावः गृह्यते तत्र अन्वय व्यतिरेक सहचाराभ्यां कार्यकारणभावः गृह्यते इति स्थितिः। तर्हि प्रकृते अपि मिथ्याज्ञान प्रयुक्तः अयं वर्णाश्रमादि व्यवहारः इति दर्शयितुं मिथ्याज्ञानसत्वे वर्णाश्रमादि व्यवहारसत्वं, मिथ्याज्ञानाभावे वर्णाश्रमादि व्यवहाराभावः इति अन्वय व्यतिरेक सहचारौ प्रदर्श्यते। क्षन्तव्यः मिथ्या सम्यक्। तर्हि जागृतावस्थायां मिथ्याज्ञानं वर्तते इति कृत्वा वर्णाश्रमादि व्यवहारो वर्तते इति तत्र दृष्टं, जागृतावस्थायां दृष्टम् इति कृत्वा अन्वयः लब्धः। परन्तु मिथ्याज्ञानाभावे व्यवहाराभावः अपि दर्शनीयः, तथा सति व्यतिरेकोऽपि सिद्ध्यति इति कृत्वा अग्रे सुषुप्त्यवस्थायां मिथ्याज्ञानाभावात् एतादृश व्यवहाराभावः वर्णाश्रमादि व्यवहाराभावः इति प्रदर्श्यते। पश्यन्तु, अवतरणिकां पठामि। वर्णाश्रमादि व्यवहारस्य मिथ्याज्ञानमात्रमूलत्वेन मिथ्यात्वं दृढयितुं तद्व्यतिरेके मिथ्याज्ञान व्यतिरेके सुषुप्तौ तद्व्यतिरेकमाह वर्णाश्रमादि व्यवहारस्य व्यतिरेकमाह अभावमाह इति। श्लोकः न माता पिता वा न देवा न लोकाः न वेदा न यज्ञा न तीर्थं ब्रुवन्ति सुषुप्तौ निरस्तादिशून्यात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम् इति। मे इति पुनः अनुवर्तते। देहाभिमानवतः एव माता इत्यादि मम माता मम पिता मम आराध्याः इमे देवाः मया प्राप्याः इमे लोकाः मदर्थं कर्म विधायकः अयं वेदः मया कर्तव्याः इमे यज्ञाः मया पुण्यं प्राप्तुम् अत्र तीर्थं प्रति तीर्थक्षेत्रादिकं प्रति गन्तव्यम् इत्यादि व्यवहारो भवति। सुषुप्तौ देहाभिमानः न वर्तते इति कृत्वा न मम माता इति न ब्रुवन्ति, मे पिता इति न ब्रुवन्ति, एवं देवाः इति न ब्रुवन्ति, एवं लोकाः इति न ब्रुवन्ति, एवं वेदाः इति न ब्रुवन्ति, यज्ञाः इति न ब्रुवन्ति। मे मया कर्तव्याः यज्ञाः इत्यादि अध्याहार्यं तत्र मे यज्ञाः इति न ब्रुवन्ति, एवं तीर्थम् इति च न ब्रुवन्ति इति कृत्वा तत्र मिथ्याज्ञानाभावात्
तादृश व्यवहाराभावः अतः तस्य मिथ्यात्वं सिद्ध्यति इति प्रथमार्थस्य अर्थः वर्तते। तत् पठामि। द्वितीयेन अर्थेन कश्चित् अन्यः अर्थः उच्यते, तदग्रे पश्यामः। प्रथमार्थं किञ्चित् पंक्तिषु पश्यामः। न मातेति, माता जनकस्त्री, पिता जनकः पुमान्, देवाः इन्द्रादयः आराध्याः। इदं सर्वमपि निगतव्याख्यातमस्ति, पठनेन एव अवगम्यते इति कृत्वा न व्याख्यायते। यत्र व्याख्यानस्य अपेक्षा अस्ति तत्र तत्र व्याख्यायते। देवाः इन्द्रादयः आराध्याः, लोकाः तदाराधनफलानि स्वर्गादीनि। देवादि आराधनेन लभ्याः ये स्वर्गादयः वर्तन्ते ते एव अत्र लोकाः इत्यनेन विवक्षिताः। लोकाः तदाराधनफलानि स्वर्गादीनि। वेदाः लौकिकप्रमाण अप्रतिपन्न हिताहितसाधनता प्रतिपादकानि ब्रह्मप्रतिपादकानि च प्रमाणवाक्यानि। वेदाः नाम प्रमाणवाक्यानि। तैः किं सिद्ध्यति इति चेत् हितार्थं किं कर्तव्यम्, अहितार्थं किं न कर्तव्यम् इति कर्माणि तत्र प्राप्यन्ते। मम स्वर्गादिप्राप्त्यर्थम् एतादृशं कर्म कर्तव्यम् इति वेदेन विधीयते, यत् लौकिकप्रमाणैः अप्रतिपन्नं। तत्र वेदः कस्मिन् अर्थे प्रमाणं भवति इत्यत्र इदं वचनं तत्र सहकरोति। किमिति? लौकिकप्रमाणैः यदवगन्तुं न शक्यते तस्मिन्नेव अर्थे वेदः प्रमाणं भवति। तर्हि लौकिकैः प्रमाणैः मद्धितार्थं किं कर्तव्यं, किं कर्म कर्तव्यम् इति तत्र वेदः वदति। इत्थमेव किं न कर्तव्यम्, अहितं भवति इति कृत्वा किं न कर्तव्यम् इति च वेदः वदति। इत्थमेव ब्रह्मप्रतिपादकमपि तद् भवति इति कृत्वा ब्रह्मप्रतिपादकानि च प्रमाणवाक्यानि वेदाः इत्यनेन उच्यते। यज्ञाः पुनः पंक्तिं पठामि। वेदाः लौकिक प्रमाण अप्रतिपन्न हिताहित साधनता प्रतिपादकानि ब्रह्म प्रतिपादकानि च प्रमाणवाक्यानि। यज्ञाः स्वर्गादि साधनीभूताः ज्योतिष्ठोमादयः। तीर्थं यज्ञादि साधनीभूतः कुरुक्षेत्रादिदेशः। तत्र यज्ञादि साधनीभूतः इत्यनेन आदिशब्देन पुण्यकर्म कर्तुं स्थानम् इति आशयः विवक्षितः अस्ति। तीर्थं नाम पुण्यप्राप्त्यर्थं स्थानम्। तीर्थं यज्ञादि साधनीभूतः कुरुक्षेत्रादिदेशः। एवं न केवलं पुण्यं पुण्यक्षेत्रम् अपितु पापकर्म साधनानि अपि अत्र सर्वमपि ग्राह्यं वर्तते इति तदुच्यते अग्रे। एवं पापकर्म साधनानि अपि अत्र उपलक्षणीयानि। नाम किं सुषुप्त्यवस्थायां केवलं पुण्यं न वर्तते अथवा पुण्य साधकानि कर्माणि न सन्ति इति न, किमपि पापकर्म साधनानि अपि तत्र न सन्ति, किमपि नास्ति इति आशयेन उच्यते। एवं पापकर्म साधनानि अपि उपलक्षणीयानि, तेषाम् अभावः तत्र वर्तते इति वक्तुम्। कुतः तेषाम् अभावः इति चेत् सर्वेषां देहाभिमानमूलकत्वात्। तदभावे देहाभिमानाभावे स्वतः असंगस्य आत्मनः तैः सम्बन्धाभावात् तेषाम् अविद्यमानता एव इति। सर्वेषां देहाभिमानमूलकत्वात् तदभावे देहाभिमानाभावे स्वतः एव आत्मनः स्वतः एव असंगस्य संबंधाभावात् एतैः संबंधाभावात् तेषाम् अविद्यमानता एव इत्यर्थः। पुनः पंक्तिं पठामि। सर्वेषां देहाभिमानमूलकत्वात् तदभावे स्वतः संबंधाभावात् अविद्यमानता इत्यर्थः। तत्र इदानीं अस्मिन्नेव अर्थे श्रुतिः प्रमाणत्वेन प्रदर्श्यते। श्रुतेरपि अर्थः अत्यन्तं सुलभो वर्तते। श्रुतिं पठामि, पश्यन्तु। तथा च सुषुप्तिं प्रकृत्य श्रुतिः। अत्र सुषुप्तौ पिता अपिता भवति, माता अमाता, लोकाः अलोकाः, देवाः अदेवाः, वेदाः अवेदाः। न केवलम् एतावत्, न केवलं पुण्यसम्बन्धिनः पापसम्बन्धिनः अपि न भवन्ति इति वक्तुम् अग्रिमः भागः। तत्र स्तेनः अस्तेनो भवति। स्तेनः नाम चोरः, चोरः अचोरो भवति, भ्रूणः अभ्रूणः भवति। भ्रूणः नाम
भ्रूणहत्यां यः कृतवान् सः भ्रूणः, भ्रूणो नाम शिशुः, शिशुहत्यां यः कृतवान् सः भ्रूणः इत्युच्यते। सः अभ्रूणः भवति। चाण्डालः अचाण्डालो भवति। चाण्डालः नाम किं शूद्रस्य ब्राह्मणस्त्रियाम् उत्पन्नः चाण्डालः इत्युच्यते। सः चाण्डालः अचाण्डालो भवति। पौल्कसः अपौल्कसः भवति। पौल्कसः नाम शूद्रस्य क्षत्रियस्त्रियाम् उत्पन्नः पौल्कसः इत्युच्यते। सः पौल्कसः अपौल्कसः भवति। श्रमणः, श्रमणो नाम सन्यासी, परिव्राट, सः श्रमणः अश्रमणो भवति। सुषुप्त्यवस्थायां सः श्रमणः अश्रमणो भवति। तापसः तपस्वी, अतापसः अतपस्वी भवति इति। न केवलम् एतावत्, तस्य पुण्येन कर्मणा अपि तदा सम्बन्धो न भवति, पापेन कर्मणा अपि सम्बन्धो न भवति इति अग्रे। अनन्वागतं पुण्येन, पुण्येन सह अनन्वागतो भवति, असम्बद्धो भवति। एवं पापेन अपि अनन्वागतो भवति, असम्बद्धो भवति। किमर्थम् इति चेत् अग्रे हेतुरुच्यते। तीर्णो हि तदा सर्वान् शोकान् हृदयस्य भवति। हृदयस्य सर्वान् शोकान्, एतत् कारणीभूतान् मोहान् इत्यर्थः तत्र। तर्हि सर्वानपि मोहान् हृदयस्य तत्काले तीर्णः सः भवति इति कृत्वा, तीर्त्वा तत्काले भवति इति कृत्वा, तस्य तत्काले इमे सर्वेपि न भवन्ति इत्याशयः। पश्यन्तु, पंक्तिं पठामि। इत्याद्याः अभिमानाभावे, देहादि अभिमानाभावे सर्व अनर्थ निवृत्तिम् अनुवदन्ति। एवं लोकसिद्धमेव अत्र अनुवदन्ति इति शब्दोऽपि सम्यक् ज्ञात्वा लिखितः अस्ति। नाम अस्माभिः अननुभूतः कश्चिदर्थः श्रुत्या उच्यते इति न, अपि तु अस्माभिः प्रतिदिनं सुषुप्त्यवस्थायाम् अनुभूतमेव अत्र अनुद्यते, श्रुतिः एवम् अनुवदति इति लिखति। इत्याद्याः अभिमानाभावे सर्व अनर्थ निवृत्तिम् अनुवदन्ति इति श्लोकस्य प्रथमार्धं, प्रथमः यः अर्धभागः अस्ति सः समाप्तः अस्ति। अग्रे समयः अस्ति, इतोपि किञ्चित् अयमपि येनमपि भागम् उक्त्वा समापयामि। ननु सर्वव्यवहाराभावे इदानीं यदि सुषुप्त्यवस्थायां किमपि नास्ति इत्युच्यते, सुषुप्त्यवस्थायां किमपि नास्ति इत्युच्यते, तर्हि शून्यता स्यात् खलु। आत्मनः तत्र शून्यत्वप्रसङ्गः इति शून्यता आक्षिप्यते। ननु सर्वव्यवहाराभावे शून्यता एव स्यात् इति। तत्र तस्य निराकरणार्थं तत्र अग्रिमः भागः श्लोके लिखितः। किमिति? सुषुप्तौ निरस्तादिशून्यात्मकत्वात्, निरस्तादिशून्यात्मकत्वात् तदेको वशिष्ठश्चिवः केवलोऽहम् इति। तत्र एकः अद्वितीयः आत्मा अवशिष्टो वर्तते इति। अस्य पदस्य को अर्थः? निरस्तादिशून्यात्मकत्वादिति। निरस्तम् अतिशून्यात्मकत्वं यस्मात् तत् चैतन्यं निरस्तादिशून्यात्मकत्वं। सम्यक् तत्र मनः स्थापनीयं। निरस्तम् अतिशून्यात्मकत्वं यस्मात् चैतन्यात् तत् चैतन्यं निरस्तादिशून्यात्मकत्वं। तादृशं चैतन्यं तत्र वर्तते इति कृत्वा तत्र शून्यता नास्ति इत्यर्थः। सुषुप्त्यवस्थायाम् एतादृशं चैतन्यं तत्र वर्तते इति कृत्वा तत्र शून्यता नास्ति इति अर्थः विवक्षितः अस्ति। अत्र मूले भावप्रधानः निर्देशः इति लिखितमस्ति। भावप्रधानः निर्देशो नाम कः इति चेत्, तत्र तर्कसङ्ग्रहादिग्रन्थेषु मानव्यवहारासाधारणं कारणं परिमाणं तच्चतुर्विधम् अणुमहद्दीर्घं ह्रस्वं चेति इति पङ्क्तिरस्ति। तत्र अणु महत् दीर्घं ह्रस्वम् इति शब्दः वर्तते। अणु इत्यनेन कश्चित् पदार्थः अवगम्यते किल। अणु इदं वर्तते, महदिदं वर्तते, महान् अयं वृक्षः इति महदिति शब्देन यद्यपि पदार्थः अवगम्यते, तर्हि चतुर्विधं परिमाणमित्युक्त्वा महान् इति शब्दः कथं प्रयुक्तः इति चेत् तत्र भावप्रधाननिर्देशः इत्युच्यते। नाम तत्र अणुत्वं महत्त्वं दीर्घत्वम् इति वक्तव्ये अणुमहद्दीर्घम् इति शब्दः प्रयुज्यते। यद्यपि तथा प्रयुक्तं, परन्तु सः भावप्रधाननिर्देशः इति कृत्वा अणुत्वं महत्त्वम् इत्येव तत्र विवक्ष्यते।
तद्वदेव अत्रापि निरस्तातिशून्यात्मकत्वादिति निरस्तातिशून्यात्मकत्वम् इति भावप्रधाननिर्देशः इति कृत्वा निरस्तातिशून्यात्मकत्वं चैतन्यं निरस्तातिशून्यात्मकत्वत्वं तत्र चैतन्ये इति निरस्तातिशून्यात्मकत्वत्वात् चैतन्यं तत्र शून्यं न भवति तत्र चैतन्यं वर्तते यतः चैतन्यं वर्तते अतः तत्र शून्यता न भवति इत्यर्थः विवक्षितः अस्ति पश्यन्तु पंक्तिं पठामि अस्तु अग्रेपि किञ्चित् वदामि अनन्तरं पंक्तिं पठामि तत्र निरस्तातिशून्यात्मकत्वं कथं भवति तर्हि चैतन्ये इति चेत् सुषुप्तौ सुषुप्तिसाधकत्वेन तस्य स्थितिः तत्र किम् आत्मनः आक्षेपो भवति कथम् आक्षेपो भवति नाम आत्मा तत्र आक्षिप्यते इति कथम् इति चेत् पश्यन्तु आत्मा इदानीं सुषुप्तिः इति या वर्तते सा एका अवस्था अवस्थायाः कश्चित् साक्षी अवस्थावान् कश्चित् अपेक्षितः एव यदि सुषुप्तिः इति काचित् अवस्था इत्युच्यते सुषुप्तिः इति काचित् अवस्था इति कृत्वा सा अवस्था अवस्थावन्तं कञ्चित् आक्षिपति स च आत्मा इति कृत्वा तत्र सर्वशून्यता नास्ति इति अपि च यदि तत्र आत्मापि नास्ति इत्युच्यते किमपि नास्ति इति उच्यते तर्हि ततः सुषुप्तेः पुनरुत्थानमेव न स्यात् यतः तत्र आत्मा इति कश्चित् साक्षी सुषुप्तेः साक्षी कश्चित् वर्तते आत्मा अत एव ततः सुषुप्तेः पुनरुत्थानादिकम् उपपादयितुं शक्यते नियन्तुः तत्र कस्यचित् सत्त्वात् अन्यथा तत्र सुषुप्तेः पुनरुत्थानादिकं न स्यादिति कृत्वापि तत्र कश्चित् साक्षी सुषुप्तिसाधकत्वेन कश्चित् आत्मा वर्तते इत्युच्यते अतः एव तत्र शून्यात्मकत्वं भवति इति समाधानम् पश्यन्तु ननु सर्वव्यवहाराभावे शून्यता एव स्यात् नेत्याह निरस्तातिशून्यात्मकत्वादिति निरस्तम् अतिशून्यात्मकत्वं यस्मात् तत्तथा तत् निरस्तातिशून्यात्मकत्वं तस्मात् निरस्तातिशून्यात्मकत्वादिति भावप्रधानः निर्देशः इति लिखितम् निरस्तातिशून्यात्मकत्वम् इति भावप्रधानः निर्देशः तर्हि तत्र हेतुत्वेन अग्रे तस्य आत्मनः सुषुप्तिसाधकत्वात् पुनः उत्थान अनुपपत्तेश्च तत्र कश्चिदस्ति इति सिद्ध्यति इति कृत्वा न शून्यता प्रसङ्गः इति यद्यपि शून्यता अस्माभिः प्रागेव निरस्ता अस्ति प्रथमे एव श्लोके न खम् इति शून्यवादः तत्र निरस्तः तथापि अत्र पुनरपि तत् निराक्रियते नाम अग्रे निरस्तातिशून्यात्मकत्वादित्यस्य द्वितीयं व्याख्यानं किञ्चित् वर्तते तद्वितीयं व्याख्यानम् एतदर्थमेव आरब्धं यतः प्राक् शून्यवादः निरस्तः अतः पुनः तन्निरसनार्थम् अत्र प्रयासः न क्रियते निरस्तातिशून्यात्मकत्वादित्यस्य अपरः एव अर्थः अग्रे क्रियते इति स्थितिः अस्मिन्नेव अर्थे काचित् श्रुतिः प्रमाणत्वेन काश्चित् श्रुतयः प्रमाणत्वेन प्रदर्श्यन्ते तत्र सुषुप्तिं प्रकृत्य अविनाशी वा अरे अयमात्मा अनुच्छित्य धर्मा इति उक्तम् नाम अविनाशी नाम अविकारः तर्हि अविकारः विकाररहितः नाशरहितः इत्यर्थः तर्हि नाशरहितः अयम् आत्मा अविनाशी इति कृत्वा तत्कालेपि वर्तते इति अनुच्छित्य धर्मा इत्यस्य आत्मनि वर्तमानाः धर्माः तत्र ये आत्मनि ये धर्माः वर्तन्ते यद्यपि अपृथक्भूताः तथापि धर्मत्वेन व्यवह्रियमाणाः चैतन्यत्वादयः चैतन्यत्वम् इति न चैतन्यम् इति वक्तव्यं चेतनत्वादयः धर्माः ते सर्वेपि अनुच्छित्य धर्माः अनुच्छित्तिः नाम उच्छित्ति शब्दस्य विनाशः अर्थः अनुच्छित्तिः नाम अविनाशः अविनाशस्वरूपाः धर्माः तस्मिन् वर्तन्ते इति कृत्वा सः आत्मा तत्काले वर्तते इति आशयेन लिख्यते अविनाशी वा अरे अयमात्मा अनुच्छित्य धर्मा इति अतः एतादृशस्य आत्मनः तत्काले नाशो नास्ति इति कृत्वा सः तत्र वर्तते इति अपि च तत्काले तस्य व्यवहाराभावे हेतुः वक्तव्यः खलु तदर्थमुच्यते मात्रा असंसर्गस्तु तदा अस्य भवति मात्राः नाम मीयन्ते इति मात्राः मीयन्ते नाम ज्ञायन्ते
के विषयाः तर्हि विषयैः असंसर्गस्तु तत्काले अस्य भवति अस्य आत्मनः मात्रा असंसर्गः अस्य असंसर्गस्तु भवत्येव इति मात्रा असंसर्गस्तु अस्य आत्मनः तत्काले भवति इति अपरा श्रुतिः इतोपि एका श्रुतिः उच्यते यद्वै तन्न पश्यति पश्यन् वै तन्न पश्यति न हि द्रष्टुः दृष्टेः विपरिलोको विद्यते अविनाशित्वात् न तु तद्द्वितीयमस्ति ततः अन्यत् विभक्तं यत् पश्येत् इति नाम यद्वै सुषुप्तौ न पश्यति इत्युच्यते तत्र सुषुप्तौ न पश्यति इति यः व्यवहारः सः आत्मनः अभावान्न आत्मा तत्र पश्यन्नेव न पश्यति तत्र आत्मनः द्रष्टुः अभावः न वर्तते द्रष्टा तत्र पश्यन्नेव ज्ञानस्वरूपः आत्मा तत्र भवन्नेव न पश्यति इति अर्थः विवक्षितः अस्ति तर्हि अदर्शने को हेतुः दर्शने च को हेतुः इति चेत् न हि द्रष्टुः दृष्टेः विपरिलोपो विद्यते द्रष्टुः आत्मनः दृष्टिविपरिलोपः नाम ज्ञानस्वरूपस्य नाशः नास्ति इति कृत्वा तत्काले अपि ज्ञानस्वरूपः आत्मा तत्र वर्तते यतः सः अविनाशिस्वरूपः तस्य अविनाशित्वं वर्तते तर्हि प्रश्नः स्यात् तर्हि पश्यन् वै पश्यति पश्यन् वै तन् न पश्यति इति कथम् पश्यन्नेव द्रष्टृस्वरूपः एव आत्मा ज्ञानस्वरूपः एव आत्मा तत्काले न पश्यति किञ्चित् न प्रकाशयति इति कथम् उच्यते तर्हि इति चेत् अयं यः दर्शनाभावः सुषुप्तौ वर्तते अयं दर्शनाभावः द्रष्टुः अभावान्न अपि तु किञ्चित् दृश्यं नास्ति इति कृत्वा द्वितीयं तस्मात् आत्मनः द्वितीयं किञ्चित् तत्र नास्ति अतः तत्र प्रकाश्यं किञ्चित् नास्ति इति कृत्वा सः तत्र किमपि न प्रकाशयति इति पश्यन्नपि न पश्यति इति कुतः तत्र दृश्यं तत्र दर्शनार्थं किञ्चित् नास्ति इति कृत्वा एतद् अतिरिक्तम् एतद् विभक्तं किञ्चित् तत्र नास्ति इति कृत्वा तत्र व्यवहारः नास्ति आत्मा तु द्रष्टृस्वरूपः ज्ञानस्वरूपः तत्र वर्तते एव इत्याशयः यद्वै तन्न पश्यति पश्यन् वै तन्न पश्यति यतः न हि द्रष्टुः दृष्टेः विपरिलोपो विद्यते विपरिलोपः नाम नाशः तत्र द्रष्टुः दृष्टेः विपरिलोपः नाशः न वर्तते कुतः अविनाशित्वा तस्य अविनाशित्वा न तु तत् तर्हि कुतः सः न पश्यति तत्काले इति चेत् न तु तद्द्वितीयमस्ति ततः अन्यत् विभक्तं यत् पश्येत् ततः अन्यत् द्वितीयं किञ्चित् नास्ति ततः विभक्तं किञ्चित् तत्र नास्ति इति कृत्वा तत्र सः किञ्चित् न पश्यति इत्यादि श्रुतिभ्यश्च आत्मचैतन्यस्य सुषुप्तौ न शून्यता इत्यर्थः इति सिद्धः आत्मनि सुषुप्त्यवस्थायाम् आत्मनः न शून्यता इत्यर्थः सिद्धः तस्मात् एतद् यद्यपि निराकृतमेव प्रागुक्तं किल तदेव लिखन्ति निराकृतमपि एतत् पुनरपि स्थूणानिखननन्यायेन निराक्रियते कश्चित् किं स्तम्भविशेषः निखातोपि तत्र मृदि स्थापितोपि खननं कृत्वा स्थापितोपि पुनरपि तस्य दार्ढ्यं भवति इति कृत्वा पुनः तस्य एवं चालनेन तत् पुनः यथा दृढीक्रियते तद्वत् निराकृतमपि एतत् पुनरपि गुणानिखननन्यायेन निराक्रियते पुनः निराक्रियते लिखितम् पुनः इदानीं द्वितीयं व्याख्यानं किञ्चित् वर्तते निरस्तादिशून्यात्मकत्वादित्यस्य तत्तु प्रागेव शून्यवादस्य निराकरणं कृतं वर्तते इति कृत्वा पुनः यत्नः न क्रियते इति पक्षमादाय अस्य अपरः अर्थः उच्यते इति स्थितिः अत्र स्थापयामः मङ्गलं करोमि श्री शंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणादसानां बोधाय प्रश्नाः सन्ति चेत् प्रष्टुं शक्यते प्रश्नः नास्ति किन्तु अवगन्तुं कठिनत्वं तु अवश्यम् अस्ति तत् पुनः पुनः श्रोतव्यम् एव अवश्यम्
अपि किमपि च न अवगम्यते। एतादृशे गभीरे शास्त्रे मम